तत्। हर हर महादेव। हरिः ओं गणानान्द्वा गणपतिगुं हवामहे, प्रियानान्द्वा प्रियपतिगुं हवामहे, निरीनान्द्वा निरिपतिगुं हवामहे। वसो ममयाहमजानि गर्वधमात्वमजासि गर्वधं मा गायत्रे त्रिषु जगति अनुषुभङ्ग्यास हेतुस्नेहागकुप्सूजीवीरमयन्तत्वाद्विपदाया चतुष्पदा त्रिपदाया च षट्पदाः विच्छन्दाया सुछन्दाः सूजीवीरमयन्तत्वा सहस्तोमाः सहजन्दशयावृतः स प्रमार्गसुतदैव्याः पूर्वेकां पन्थामनरुश्रीरा अन्वाले वीरे रथो नरश्मिन्न यजाग्रतो दूरमुदयते दैवन्तद् सुखदैवैति दूरं गमं ज्योतिकां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। येन कर्माण्णवसो मणिगिणो यज्ञे गणवन्ति कुधीराहितपूर्वं यक्षमन्तः यानां तन्मे मनः शिवसङ्कल्पमस्तु। यत्प्रज्ञानमुदचेतो ज्योतिरन्तर्मृतं जासु यस्मान्नरिति कञ्चन क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। येनेदं भूतं भुवनं भविष्यत् प्रगृहीते ममृतेन सर्वं येन कस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु। यस्मिन् ऋचः सामयुगुं यस्मिन् तिष्ठता रथाना भावी द्वारा यस्मिन् सर्वमूतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। सुखारतिरश्वानिवचन् मनुष्याने नियत विश्वविभाजिन इव तिरुपतिष्ठं यद रिञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। हरि ओं मा सहस्रशीर्षा पुरुषा सहस्राग्र सहस्रपाद भूमिगुं सर्वतस्वादशाङ्गुलं मा पुरुष एवेदगुं सर्वं विभूतिमिजभाव्यं उतामिदतु शेषानुधन्येनातिरोहति येतावानस महिमातो जायां च पुरुष पादोदविश्वाभूतामितपादसामृतन्दिवे त्रिपादो तत्पुरुषपादोऽस्य आवत्पुनः ततो विराट जायत विराजो वदि पूरुकास्यातोऽत्यर्जपशाधून्मतपुरः तस्मादग्नात् सर्वहुतः समृतं जगदाज्यं पशुता चक्रे वायव्यानारण्याग्राम्यान्वये तस्मादग्नात् सर्वहुतर्जः सामान्यनिरे छन्दाग्निरे तस्माद्यजु तस्माद् जायत तस्मात् स्वाजाजन्त जेके चोभयातः गावो हजनिरे तस्मात् तस्मात् जादाजाव्यः तं यज्ञं बलिः प्रोक्षन् पुरुषं जातमकृता तेन देव अयजन्त साधारिकयचे यत्पुरुषं वेदतु कल्पयन्न मुखं किं शासीत् किं बाहु किमु रूपादा उच्येते। ब्राह्मणो समुखमासीत् बाहुराजन्न कृतः ऊरुरसैर्वैजावृतागुंशूद्रो जायत चन्द्रमा मनसो जातयक्षोः सूर्यो जायत श्रोत्रात् बाह्यप्राणच मुखादग्निरजायत नाम्भ्यासीदन्तर्जगुंशिष्णुदौः समर्दत भूमिदिशः श्रोतया लोकान् कल्पयन्न पुरुषेण विग देवाय गमदन्वतपसन्तोषासीदाजं ग्रीष्महाशरतवे सप्ताशासन्वरितश्रीसप्तसमितः कृताः देवाय दग्नं तन्वानवदनं पुरुषं पशुं यज्ञेन क्रमयन्त देवास्तानि धर्मान् प्रतिमान्यासन्नतेहनाकं महिमानः चन्द्रत्र पूर्वे साध्याः सन्ति देवाः अद्याः संवृता पृथिवीरसा च विश्वकर्मणः समवर्तताग्रे तस्य तुष्टा विदधद्रूपमेति तन्मर्तसदेव त्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तामसः परस्तात् तमेव विद्वात् मृतुमेति नान्यः पन्था विदधे यनाय। प्रजापतिशरद्गर्भे अन्तर्जायमानो बहुधा विजायते दश योनिं परिपश्यन् धीरा तस्मै स भुवनानि स्व जो देवेभ्याधिपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुजाय ब्राह्मणे रुजं ब्राह्मण जनयतु देव आविरत ब्रुवन्न यस्वैवं ब्राह्मणो विद्यातस्य देवासन्नवसे श्रीशते लक्ष्मीशवज्ञावहोरात्रे पार्श्वे नक्षत्राणि रूपमश्नो व्याप्तं घ्रन्निकाणामुम्मैघाण सर्वलोकं मैघाण। हरि ओं महाशुशिशानो विकभो न भीमो घनागराक्षोभणचकणीनां सङ्क्रन्दनो निमिक एकविरशतपुंसेन अयत्साकमिन्द्रः सङ्क्रन्दनेन निमिघेन जिष्णा जुत्कारिणदुश्चवनेन धृष्णा तदिन्द्रेण च तदं विधो नरगवतेन विष्णा सैगवस्तैः न सनिखङ्गभिर्वशीषष्टाशयुध इन्द्रो गणेन सगुं श्रेष्ठजित् सोमबाहो ऊर्ध्वगुन्द्रा विरस्ता बृहस्पते परिधियार्थेन रक्षोहामित्रान् अपबाधमानो प्रणो जलायनस्माकं मे विदारधानं बलविज्ञाय सविरा प्रविराज स्वान्वाजिसः मानुग्रह अभिवीरो अपि सत्त्वासौ जाजय मित्र रथमातिष्ठको विघद गोद्रभिदं गोभिदं वच। बाहुं जयन्तमृणन्दमोजसा हिमपुंसजातानुवीरदतमिन्द्रपुंसकायो अभिगोत्राणि सहसा गामानयदौ वीरः शतमिन्दुरिन्द्राशुस्य पृथनाघातस्माकंसेनाप्रयसु इन्द्रियासा नेता बृहस्पतिदक्षिणा यज्ञः पुरहेतु सोमादेवसेनानां जयन्तीनां मरुतो यन्त्वग्रम्ब इन्द्रस्य विष्णोवरुणस्य राज्ञ आदित्यानां मरुतकुं षड्दौरदम्ब वामनसां भुवनाच्यवनां गो गो देवानया जयतामुदस्ताद उदर्कयमकवन्नायुधा सत्त्वानां मामकानां मनागुंसुधन्वाजिनां वाजिनां दुर्धानां जयन्तायं भूकाः अस्माकमिन्द्रः समृते कुजस्माकं मया कविता जयन्दो अस्माकं वीर उत्तरे बन्धुस्मां उदयभावदावेगोमिकाञ्चित्तं प्रतिलोभयन्ति गणान्यन्मा भुवे अभिप्रेतहे निधरस्वशौकरन्तेनामृतातमसा परापसराज्ये ब्रह्मसंशिरे गच्छामि प्रवद्यस्वामिकांश्चोनचिका जयता जयतामेन्द्रो वसमेषु उग्रा वसन्तो बाहो नादृशादासदा असौ यासि नामरुदः परेकामपैतेन उषसर्पर्धमानता उपव्रतेन यथा मो अन्योनन्मजानन्नबाणदन्ति कुमाराभिषिका इव तन्न इन्द्रो बृहस्पतिरतिः शरमेजतु विश्वाहा समेजतु विद्मानिवरुणाचार्यामि सोमचर्चमितिर्निवस्तम्भम् उरुर्परियोगमस्ते कृणन्तु जन्तानुदेवा मदन्तु हरिः ओं हरिः ओं बिभ्रार्बिहपिबतु सौम्यं मध्वायुर्ददज्ञप ताव्यकृतं मद्बाधजूतो अवेराक्षतिमनप्रजाः उपभोगादापुरदाभ्रियादिविरुद्धजातवेदसन्ते वन्ति केतवति विश्वाय सूर्यमेन पावक चक्षुषा येन पावक जटिला पूर्णतञ्जना नन्दं वरुणाय पश्यसि तैभ्यः तद्दुर्यागतं शरदेन सूर्यतुजा मध्वायकं समञ्जाते नमृता येन तेन चित्रं देवानां समृता पूर्वदा विदुरे मदा जयसुदादिं परिगतकुसर्विदम्ब प्रतीजनं वृजनं दुहसे धुनिमाशून्यन्तमनुयासु वरधसे अयं वेन ज्योतिर्कृष्णिगर्भा ज्योतिर्जरायुरसभिमानो इमं संयमे सूर्यशशुन्निकृपा अतिवीर्यन्ति जं देवानमुदगां धनिकं चतुर्मेरसुवर्णसाग्नया प्राध्यापतिबन्धर्चुं सूर्यात्मा जगत्सर्गश्च आन ईडाविरोधेषु अस्ति विश्वानरासविदा देव एधु अपि यदा युवानो मसदानो विश्वान् जगद्विजयमनीका यत् जगच्च वेदहन्नदगा अपि सूर्य सर्वतन्त्रविश्वदर्शतो ज्योतिः सूर्य विष्णुवासीरोचनं तत्सूर्यस्य देवतन्महिमत्वं मध्याकृतकृतपुंसति भारतीरवियुक्तहरितः सदसाद्रात्रे वासतं ते समस्मै तन्मितरुणस्यापि चक्षे सूर्योरेवं गृह्णे दे देवरूपस्ते अनन्तमङ्गलसदस्य पाचकृतमद्धरन्ति संभरन्ति बणमहाङ्गसि सूर्यवटादिति महाङ्गसि मदे सदमहिमान् हस्ते दादेव महाङ्गसि बडसूर्यश्रावसा महाङ्गसि सद्रादेव महाङ्गसि मन्नः देवा नम सूर्यपुंसो सूर्यः पुरोहितो विभुजितोराभ्यां जायन्ति सूर्यं श्वेतं सुरक्षितो वसूनिजा तेजनमानुषा प्रतिभागन्नदीदीमाद्या सूर्यस्य निर्गुंहसः पिता निरवद्यादतन्नो वरुणो महामान्दमतिथिः सिन्धु पृथिवी उत देवः आकृष्णन् सा वर्तमानो निवेशन्नामृतञ्चरणेन सविता रथेन देवो याति भुवनानि पश्यन्। हरिः ओम् हरिः ओम्। नमस्ते रुद्रमन्नव उदोदैकवे नमः वाभ्यामुदये नमः याते रुद्राशिपतमुरघोरा पापकाशने ध्यानसनवसन्दामय चाकशेयामि गुङ्कर्षन्तहस्ते वर्गशिवाङ्कर्ताङ्कुडिमागुंसि बुर्हन्यगद शिवेन मुचिसाद्वा गिरिशाजा वदामि यथा न सर्वमीश्वरमसुमनसा अधपूजितप्रपनिमोदयोभिषेक अहिं सर्वाञ्जव्यञ्चरवाच यातु धान्योदराजि परास्वसौ यस्ताम्र अरुण उद्भवस्वङ्गलः ते चैनगुमुदाविदो दिक्षुदासस्रोवैकवं हेडैमय असौ यो वसपति लग्रीवो विलोहितौदनं गोपादशन्नदृशन्नुदारि सदृशो प्रजातनमस्तु निर्दिवासहस्राक्षाय कीटुगतो ये अस्वानुहन्तेभ्यो ग्रन्नम प्रमुञ्च धन्वनत्वम् अव्यूरात्मजं याचते हस्तैकवा पराता भगवप विजन्दनुकवदनवशल्यो बाणवाङ्मुतानिषण्णस्य ऐकवा अपुरसनगङ्गदेः जादेहे मेरुसमस्ति बभूते तं त्यास्मान् विशितसमभ्य परिभुज परिधे धन्वानो हेतिरस्म भ्रणतु विश्वदातु वयकुसतवारस्मन्निधैतमावतधनुषकुंसत्राशदेशल्यानमुखा शिवं सुमना भव नमस्तायुधायान तृष्णभ्यामुद्रभाभ्यां धन्वने मानो महान्तमुतो मानोरकं मानकुन्दमुद मानौषिधं मानवपतिपितरं मोदमातरं मानप्रियतनु रुद्ररिका मानसगेतनये मानायोगी मानो गोपु मानश्वेपुष्क मानो वीरन्त्रभामिनो। पतिरभिगुंसिद्वाहवामेन मुर्णभावे सेनानि नमो नमो वृक्षेभ्यो केशवशुनां पदये नमो नमो शुपिञ्जराय द्विकिमते पदीनां पदये नमो नमो केशायोपवीतेन पृष्ठानां पदये नमो नमो पुरुषाय व्याधिनन्दानां पदये नमो नमो भवसहितयुगां पदये नमो नमो रोदाय यादाय नक्षत्राणां पदये नमो नमः सूताय हन्देवनानां पदये नमो नमो रोहिताय स्तपदये वृक्षाणां पदये नमो नमो भुवन्देवाय पदये नमो नमो दृढेवाय पदये नमो नमो जलोका नन्दभक्तीनां पदये नमो नमः कृष्णाय धावधिस्त्वानां पदये नमो नमः समानानां व्याधिनां पदये नमो नमः गङ्गणकौवाय तेनानां पदये नमो नमो निजेरविपरिचराय अरण्यानां पदये नमो नमो वञ्जते स्थायूनां पदये नमो नमो गङ्गणकोतिमते तस्कराणां पदये नमो नवासिकाय पुजकादुषां पदये नमो नमः सिमद्धो नग्दञ्चरद्भ्यो सुहृदां पदये नमः नमः विष्णुकीनगिरिजाकुञ्जानां पदये नमो नमः एकोमभ्यो धन्वायिभ्यो नमो नमः धन्वानिभ्यो नमो नमः आचार्भ्यो समानिभ्यो नमो नमः वेश्रियद्भ्यो विद्यद्भ्यो नमो नमः सुभाभ्यो जागृतभ्यो नमो नमः श्रेयानि व्यासीनिभ्यो नमो धावद्भ्यो नमो नमः सभाभ्यो सभापतिभ्यो नमो नमः श्वेभ्यो नमो नमः आद्यादिनेभ्यो विद्यन्तिभ्यो नमो नमः पूर्णाभ्य श्रीकुंहतिभ्यो नमो नमः गणेभ्यो गणपतिभ्यो नमो नमः राधेभ्यो राधपतिभ्यो नमो नमः कृष्णेभ्यो नमो नमः वीरोभ्यो विश्वरूपेभ्यो नमो नमः सेनाभ्य सेनानिभ्यो नमो नमः देव्यो नमो नमः क्षत्रिभ्यो संघृतिभ्यो नमो नमः अद्वर्वकेभ्यः नमस्तक्ष भ्योर्धकारेभ्यो नमो नमः सकूलालेभ्यः कर्मालेभ्यो नमो नमः निगादेभ्यो पुष्पेभ्यो नमो नमः स्वनेभ्यो मृगयोभ्यः नमो नमः स्वभ्यः स्वपतिभ्यो नमो नमः भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः कपर्दिने कयुक्तकेशाय च नमः सहस्राख्याय च तुधन्वने च नमो कृषियाय च रुविष्टाय च नमो मेरुसमाजे कुमते च नमो रस्वाय च वामनाय च नमो बृहते च वर्गेसे च नमो वृद्ध्याय च वृद्धे च नमो ज्ञाय च प्रथमाय च नमः आशवाय आशवे च धीराय च नमः शिखराय च सिद्ध्याय च नमो ऊर्म्याय च वसन्याय च नमो नादाय च दिव्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च अपरजाय च नमो मध्यमाय च अपगल्भाय च नमो जगन्याय च बौद्ध्याय च शोभ्याय च प्रतिचर्याय च नमो याम्याय च क्षेम्याय च नमः श्लोकाय च अपसन्याय च नमो उर्वर्याय च कल्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः अशुहेनाय च अशुरदाय च नमः शूराय च भेदिने च नमो विल्मिने च कवचिने च नमो अवरोधिने च नमः सुधाय च सुधेनाय च नमो सुयाय च अरण्याय च नमो धिष्णवे च प्रमिषाय नमो निखङ्गिणे च कुतिमतेस्त्वं आसीक्ष्णे कुवेचायुधने च नमः स्वधाय च सुधनवने च नमः सुधाय च पद्याय च नमः कायाय च नित्याय च नमः कुल्याय च सरस्य च नमो नाद्याय च वसन्ताय च नमो कूप्याय च वट्याय च नमो रुद्राय च दव्याय च नमो मेघ्याय च विद्युताय च नमो वर्षाय च नमो वात्याय च नमो रेष्माय च नमः वासव्याय च वासुभाय च नमः सोमाय च रुद्राय च नमः ताम्राय च शरुणाय च नमः शङ्कवे च पशुपतये च नमः उग्राय च भीमाय च नमोग्रेवधाय च सूर्यवधाय च नमो हन्त्रे च नीयसे च नमो वेक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयुभाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवधराय च नमः भार्याय च नमः पुत्रणाय च उत्तरणाय च नमः तीर्थाय च कुल्याय नमः षष्ठाय च फेन्याय च नमः शिखत्याय च परवाध्याय च नमः कीलपुंशिलाय च शरणाय च नमः कपदिन च कुलते च नमः हिरण्याय च प्रपद्याय च नमः व्रज्याय च घोषाय च नमः कल्प्याय च गुह्याय च नमः प्रियाय च नमः वेश्याय च नमः काट्याय च गौरीशाय च नमः शुष्क्याय च हरित्याय च नमः वागुंसव्याय च रजस्याय च नमो लोभ्याय च वलभ्याय च नमो ऊर्ध्याय च सूर्याय च नमः पर्णाय च पंशिदाय च नमः उद्गुर्बाणाय च भिघ्नते च नमः आकृते च प्रकृते च नमः धनुष्केभ्यः च वो नमो नमः वक्रिकेभ्यो देवानुगुणेभ्यो नमो विष्णुकेभ्यो नमः आनिगतेभ्यः द्राप्यान्दसस्पते दरिद्रनिर्लोहित आसां प्रजानाम् एकां पशूनां मा भेर्मारुग्मोचनमा किञ्चित् मामद इमार्द्राय दवसपगसेकपर्दिनक्षद्वीराय प्रभ्राम हेमदे दाशमशद्विपदशतुष्पदे विष्णुकृष्णक्रमे अस्मन्नातुरम्ब जातिर्द्राशिपतु नो विश्वेव विश्वाः वेगति शिवा रुद्रायस्य भेगजितया नो नृजवस्य परिणोरुद्रस्य हेते प्रणतु परित्वयशस्तुरमतिरकायोऽवस्थिरमघव आभ्यासव आवस्थिरमघवध्वस्तनुषमीढोगस्तनयामिडामीढोचम शिवतम शिवन सुमना भव परमेव च आयुधनिधाय बुद्धिमसानाचारापिनाकं बिभ्रदागिः विकेरे द्रवे लोहित नमस्तेऽस्तु भगवान् यासिस्तकुहेतस्मन्नेव नुदाः शस्त्राणि शस्त्रशोभावहेदयः दासमिशान भगवपरात्मिना मुखाकृति। असङ्ख्यातसहस्राणि रुद्रादिभूम्यामदेकांशयोजने धनवानि धनसि यस्मिन् नमतरणमन्तरिक्षे भवादि एकांशयोजने धनवानि धनसि नीलग्रीवासति किमुटादिव न गुमुद्रापसिदाः एकांशयोजने धनवानि धनमसि नीलग्रीवासति किमुटा सर्वाः क्षमाचलः एकांशयोजने धनवानि धनमसि ये वृक्षेषु नीलग्रीवाबिलोहितादुतेकांशयोजने धनवानि धनमसि ये भूतानामधिपते विशिखासः कपर्दिना एकांशयोजने धनवानि धनमसि ये भूतानामधिपते विशिखासः कपर्दिना शेषंशयोजने धनवान् धनमसि ये पथां पतिरक्षा इले आयुधा दशेकांशयोजने धनवान् धनमसि ये तीर्थानि पचन्ति शिखासकङ्कणा देकांशयोजने धनवान् धनमसि ये नेगो विदन्ते प्यात्रेकविदो जनाना देकांशयोजने धनवान् धनमसि ये अयन्तावन्त च भूयागुंश सहस्रति स्वरुद्राग्रस्य देकांशयोजने धनवान् धनमसि नमस्कृतेभ्यो ये देवी एकां वर्गमेक ते दश दश दक्षिणा दश प्रतीचि दशो दिशि दशोर्ध्वाः तेभ्यो नमन्तु ते नोडयन्तु ते यान्ति स्मो यच्चोनो द्वेषमेकान् जं वेदं नमो दुरुद्रेभ्यो ये अन्तरिक्षे एकां वादेभ्यो दश प्राची दश दक्षिणा दश प्रतीचि दशो दिशि दशोर्ध्वाः तेभ्यो नमस्तु ते नमन्तु ते नोडयन्तु ते यान्ति स्मो यच्चनो द्वेषमेकान् जं वेदं नमो दुरुद्रेभ्यो ये पृथिव्याम् एकमन्नमेकवातेभ्यो दश प्राची दश दक्षिणा दश प्रतीचि दशो दिशि दशोर्ध्वाः तेभ्यो नमस्तु ते नमन्तु ते नोडयन्तु ते यन्ति स्मो यश्चनो द्वैष्टिजमेकां जम्बिरवः हरि ओं वयगुं सोमकृते तत् भवमनोस्तनुको बिभ्रतः भजावन्तस्महि एकदेवदलभागासहस्राम्बिकाया तञ्जुक स्वाये गते रुद्रभागा आकुते पशुः अवरुद्रमतिमय देवन्द्रेमकं यदा नवस्य व्यवसाय वेगजमसि वेगजं स्वाय पुरुषाय वेगजं सकं मेघाय मेषत्रयं मगं जामस्कन्दं पुष्टिवर्धनं उर्वारुकमन्दनं धर्मुक्ष्ये मा प्रजातत्रयं मगं जामस्कन्दं प्रति वेदनम् उर्वारुकमे वन्दना इतो मुक्ष्ये मामुदा इतत्ते रुद्र एतते रुद्रा वसन्तेन परमूजपदोति यदवतन्विना कावसकृतिवासाय पुंसन्न शिवोति रुद्रायुगं यदेवेषुस्त्रयायुगं तन्नो शिवो नामासि स्वदिपिता नमस्ते अस्तु मामैकुंसे निवर्तायां अन्नादाय प्रजननाय स्पोखाय सुवीर्याय हरिः ओं उग्रस्य भीमस्य ध्वान्तस्य धूनिश सातवाञ्ज चाभियुगवासा विक्षुभा स्वाहा अग्निकुङ्गृतेनाग्निकुङ्गृताग्रेण पशुपतङ्कृत्स्न हृदयेन भवं यज्ञा सर्वमततन्नभ्यां ईशानन् मन्युना महादेव मन्दपशवे नो ग्रन्थन् वनिशृणावसि धनुषिङ्गिनि कोशाभ्यां उग्रं लोहितोयेन मित्रगुं स्वकृतेन रुद्रं दौव्यतेन मिन्द्रप्रकृतेन मरुतो बलिनेन स्याद्धनुपदा भवस्य कण्ठगुणधरस्यान्तपश महादेवस्य यगृच्छवनस्य पुलितलोमभ्य स्वानुमसदये स्वादये स्वालोहिताय स्वालोहिताय स्वा मेधुभ्य स्वा मेधभ्य स्वा माकुंसेभ्य स्वा माकुंसेभ्य स्वा स्नाभ्य स्नाभ्य स्तभ्य स्वा स्तभ्य स्वा मज्जभ्य स्वा मज्जभ्य स्वा हरेतसे स्वा पायभ्य स्वाहा यासाय स्वाहा प्रायासाय स्वाहा संयासाय स्वाहा वियासाय स्वाहा उद्यासाय स्वाहा शुचे स्वाहा शोचिते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तपसे स्वाहा द्वते स्वाहा तपमानाय स्वाहा तपदाय स्वाहा घर्मा स्वाहा निष्कृते स्वाहा प्राच्यते स्वाहा विभजाय स्वाहा यमाय स्वाहा अन्धकाय स्वाहा पृथिवे स्वाहा भ्रमणे स्वाहा भ्रमन्त्याय स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा दैवपतिभ्यः गुं स्वाहा हरि ओं वाच च मे प्रसव च मे प्रयति च मे प्रसीति च मे धीति च मे क्रतु च मे स्वर च मे श्लोक च मे श्रव च मे श्रुति च मे ज्योति च मे स्व च मे अग्निकल्पं धाम प्राण च मे आन च मे दान च मे सु च मे चित्तं च माधीतं च मे वाक् च मे मनः च मे चक्षु च मे श्रोतं च मे दक्ष च मे मनः बलं च मे गणकल्पं धाम ओज च मे सह च मे आत्मा च मे तनु च मे शर्म च मे वर्म च मे अङ्गानि च मे हस्तानि च मे वरुं च मे शरीराणि च मायु च मे जरा च मे गणकल्पं धाम ज्येष्ठं च मे आधिपत्यं च मे मन्यु च मे भामक मे नाम च मे अम्बा च मे जयमा च मे महिमा च मे वहिमा च मे प्रतिमा च मे वर्गिमा च मे द्राघिमा च मे वृद्धं च मे वृद्धि च मे गणकल्पं धाम सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे विश्वं च मे महच्च मे क्रीडा च मे मोद च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे गणकल्पन्तामृतं च मे अमृतं च मे लक्ष्मं च मे अनयामय च मे जीवातु च मे दीर्घाचं च मे अनमित्रं च मे अभयं च मे सुखं च मे शयनं च मे सुखा च मे सुखनं च मे गणकल्पन्ताम् जनता च मे धर्ता च मे क्षेम च मे देश च मे विश्वं च मे महच्च मे स्वैनिमिष मे ज्ञात्रं च मे सूच मे प्रसूच मे सीरं च मे लयच्च मे विनिकल्पन्तामाशं च मे मायाश्च मे। प्रियं च मे अनुकामं च मे कामं च मे शमं च मे भगं च मे द्रविणं च मे भद्रं च मे श्रेयः च मे वसीयः च मे यशः च मे कल्पन्तां मूर्खा च मे सुनिता च मे यवय च मे सरस च मे घृतं च मे मधु च मे सर्दे च मे सबैरे च मे कृषि च मे पृष्ठे च मे जठरं च मे औद्भित्यं च मे कल्पन्तां रयि च मे राय च मे पुरुषं च मे पुरुषे च मे विभु च मे प्रभु च मे पूर्णं च मे पूर्णतरं च मे कुयवं च मे अक्षितं च मे अन्नं च मे सूक्ष्म मे यज्ञेन कल्पन्तां वेदं च मे भूतं च मे भविष्यं च मे सुगं च मे सुमत्यं च मे रिद्धं च मे रिद्धे च मे कृतं च मे कृत्ये च मे मते च मे सुमते च मे कल्पन्तां प्रिय च मे यवा च मे माका च मे तिला च मे मधुरा च मे कलवा च मे प्रियङ्गवा च मे अर्णवा च मे श्यामका च मे निवारा च मे गोधूमा च मे मसूरा च मे कल्पन्ताम् अश्मा च मे मृतिका च मे क्रिया च मे पर्वता च मे श्रीदा च मे वनस्पतय च मे हिरण्ययं च मे अय्या च मे माशा च मे लोभं च मे सीसं च मे प्रभु च मे कल्पन्ताम् अग्नि च मे आप च मे विरुधश्च मे ओकर्य च मे कृष्णवच्चा च मे कृष्णवच्चा च मे ग्राम्या च मे पशव्यारण्या च मे वेत्तं च मे वेदे च मे भूतं च मे भूते च मे कल्पन्तां सु च मे वसति च मे कर्म च मे शक्ति च मे अर्थ च मे हेम च मे विद्या च मे गति च मे कृष्णकल्पन्ताम् अग्नि च मे इन्द्र च मे सोम च मे इन्द्र च मे सविता च मे इन्द्र च मे सरस्वती च मे इन्द्र च मे पूषा च मे इन्द्र च मे बृहस्पति च मे इन्द्र च मे यज्ञेन कल्पन्ताम् इन्द्र च मे इन्द्र च मे वरुण च मे इन्द्र च मे धाता च मे इन्द्र च मे त्वष्टा च मे इन्द्र च मे मरुद च मे इन्द्र च मे विश्व च मे देव इन्द्र च मे कल्पन्ताम् पृथिवी च मे इन्द्र च मे अन्तरिक्षं च मे इन्द्र च मे देव च मे इन्द्र च मे वसमा च मे इन्द्र च मे नक्षत्राणि च मे इन्द्र च मे दिश च मे इन्द्र च मे गणकल्पन्ताम् अगुंशुच्च मे रश्मिश्च मे दाभ्य च मे अधिपति च मे उपागुंशुच्च मे अन्तर्याम च मे ऐन्द्रवायवश्च मे मैत्रावरुण च मे आश्विन च मे ऋतिवृत्तान च मे शुक्र च मे मन्ति मे वृन्दाम आग्रण च मे वैश्वदेव च मे ध्रुव च मे वैश्वानर च मे इन्द्राग्न च मे महावैश्वदेव च मे मरुवदीया च मे निष्कबल्या च मे मसावित्र च मे सार्गवे च मे वाग्निवद च मे हरियुजन च मे गणकल्पन् अन्तामादृश च मे जमसा च मे वायव्यानि च मे द्रोणकलश च मे रावण च मे अधिकवने च मे भूतभृच्च मे आधवनीय च मे वेदे च मे अबर्हि च मे वरापभृत च मे विश्वकाकार च मे कल्पन्ताम् अग्नि च मे घर्म च मे अर्घ च मे सूर्य च मे प्राण च मे अश्वमेध च मे पृथिवी च मे दिति च मे दिति च मे देव च मे अङ्गुल्या शक्रवर्त्य च मे कल्पन्तां मृदं च मे ऋतवा च मे तपश्च मे संवत्सर च मे होरात्रे उर्वष्टि बृहद्रथं तरे च मे यज्ञेन कल्पन्ताम् एका च मे तिस्रा च मे तिस्रा च मे पञ्च च मे पञ्च च मे सप्त च मे सप्त च मे नव च मे नव च मे एकादश च मे एकादश च मे त्रयोदश च मे त्रयोदश च मे पञ्च च मे पञ्च च मे सप्त च मे सप्तदश च मे नवदश च मे नवदश च मे एकविंशति च मे एकविंशति च मे त्रयोविंशति च मे त्रयोविंशति च मे पञ्चविंशति च मे पञ्चविंशति च मे सप्तविंशति च मे सप्तविंशति च मे नवविंशति च मे नवविंशति च मे त्रिगुंशत् च मे एकत्रिगुंशत् च मे त्रयत्रिगुंशत् च मे कल्पन्ताम् चतस्र च मे अष्टौ च मे अष्टौ च मे द्वादश मे द्वादश मे षोडश मे षोडश मे विंशति च मे विंशति च मे चतुर्विंशति च मे चतुर्विंशति च मे अष्टाविंशति च मे अष्टाविंशति च मे द्वात्रिंशत् च मे द्वात्रिंशत् च मे षट्त्रिंशत् च मे षट्त्रिंशत् च मे चत्वारिंशत् च मे चत्वारिंशत् च मे चतुश्चत्वारिंशत् च मे चतुश्चत्वारिंशत् च मे अष्टचत्वारिंशत् च मे कल्पन्ताम् त्रयोभि च मे त्रयोभि च मे द्वितीयवार् च मे द्वितीयौहि च मे पञ्चाभि च मे पञ्चाभि च मे त्रिवत्स च मे त्रिवत्सा च मे तुर्यवार् च मे तुर्यहुः च मे कल्पन्ताम् पष्टवा च मे पष्टौहि च मे उक्षा च मे वशा च मे ऋगवा च मे विहा च मे अनडवा च मे धेनु च मे यज्ञेन कल्पन्ताम् वाजाय स्वाहा प्रसवाय स्वाहा पिजाय स्वाहा कृतवे स्वाहा वसवे स्वाहा अर्पदये स्वाहा अन्ये स्वाहा मुग्धाय वेनकुंषणाय स्वाहा नवीनकुंषणान्तायनाय स्वाहा अन्त्याय भुवनाय स्वाहा वनस्पतये स्वाहा देवतये स्वाहा प्रजापतये स्वाहा यन्तेरान् निद्राजन्तासि मनोर्जे द्वाविष्टयता प्रजानान्त द्वाधिपत्याय अखिलकल्पतां प्राणकल्पतां चक्षुरणकल्पतां सुरणकल्पतां वाग्णकल्पतां मानो यज्ञकल्पतां आत्मयज्ञकल्पतां ब्रह्मा यज्ञेन कल्पतां ज्योतिर्यज्ञेन कल्पतां शरीरेण पृष्ठं यज्ञेन कल्पतां कल्पतां स्तोमच स्वर्देवाकन्नमृता भूम प्रजापतेः प्रजामभूमवेक्ष स्वाहा। हरि ओं हरि ओं अर्यं वाचं पदे मनुयजोः प्रपदे साम प्राणं प्रपद्ये चक्षुष्पदं प्रपद्ये वागुज सौजमयि प्राणापाण यद् मे चित्रचक्षुषो रस्य वर्णसो वाद्रणप्रेमस्पति मे धातु मनो शन्नो भवतु भुवनस्पतिः शुभोर्भुवः स्वः। कयानुचित्रा भूवतु तिस्दा वृतसगागचिष्टावृत। कस्त्वासतो मदान्नामाकुंशिष्टो मसरन्दसद्राजिडार्जे पशु अभिगुणसखीनामविजदा चहिचिद्रां सदां भवस्यूतिभिः या त्वन्न उद्याभिः प्रबन्धसे प्रकन्नकयस्तोत्रेभ्यः वरण्यो विश्वसराजदेशं नासुदीपदेशं चतुष्पदेशं नो मित्रशं वरुणशं नो भद्रस्यमाशं नन्द्रो बृहस्पतिर्शं नो विष्णुप्रभः षण्णो वाद भवतुं शन्नतपसूर्यः सन्न कनिकृतदेवः पर्जन्यो अभिवर्धतु अहनिशं भवन्तो नः शुभं रात्रिप्रदधीयतामशन्नेन्द्राग्नि भवता भमोभिषन्नेन्द्रवरुणाराधहव्याः शन्नेन्द्रपूगणवाय सातौ शमिन्द्रा सोमा सविता संयोः शन्नो देवीरभिष्टापकुन्तु वीरशिन्योर्विसन्तुरा स्योना पृथिवी नो भवानि जरा निवेशन यच्छान सरसप्रदाः आभोष्ठामय भुवस्तान ऊर्जे तदा तनमहिणचक्षयो वशिवतमो रसस्तभाजयतेन उषतिरिव मातः तस्मारङ्गमाम ओजस जन्मदापो जनिधा जनः द्यौः शान्तिरन्तर्यं शान्तिपृथिवी शान्तिरापः शान्तिरोकदया शान्ति वनस्पतया शान्तिपुष्पेदेवाः शान्तिर्ब्रह्म शान्तिः सर्वं शान्ति शान्तिरेव शान्ति सामा शान्तिरेधि धृते धृगुङ्गमा सर्वाणि भूतानि चिन्तां कृसाहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे धृते गुङ्गमा ज्योति सन्दृशि दिव्यां शक्त्योक्ते सन्दृशि दिव्या समनमस्ते शेषोचिये नमस्ते आस्त्वर्चिके अन्यास्ते अस्मत्तबन्धु हिरे भावकोभ्यम् स्मभ्यगुं शिवो नमस्ते आयस्तो विदते नमस्ते सर्वे नमस्ते नमस्ते भगवन् यथा स्वः समीयसेतु यथा समीयसु अभयं कुरु षण्णप्रजाभ्यो पशुभ्यः सुमित्रयान आपहो खदय सन्तु मुद्रया तस्मै सन्तु जोस्मान् द्वेष्टित्याय जावयन्ति कुमत जगदेवतं पुरताक्षो मुदर्पशे मुदर्ता सदा शरदा शताधम् हरिः ओम् हरिः ओम् स्वस्ति न इन्द्रो दशवस्तिना दधातु ओम्बयः पृथिव्याम्बय ओगदीगोपयोदकन्दर्हे मयूराः पयस्वतीः प्रतिशः सन्तु मजं मां विष्णुराटमसि विष्णोष्णप्रेस्थो विष्णोः सौरसे विष्णो ध्रुवमसि वैष्णवमसि विष्णवे त्वा हरिः ओम् अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता द्वितीया देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ओं सत्यो प्रपद्यामि सत्यो नमो नमः भवे भवेनादि भवे भवस्वं मां भवद्भवाय नमः वामदेवाय नमो देशाय नमः स्वेषाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रबन्धनाय नमः सर्वभूतमनाय नमो मनोरमणाय नमः अघोरेभ्यः घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वे सर्वे नमः रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशान सर्वविद्यानाम् ईश्वर सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे सुधा शिवो ॐ शिवो नामासि स्वदितिस्ते पिते अस्तु ॐ शिवो नामासि स्वदितिस्ते पिता नमस्ते मामहि पुंसे रचना विश्वानि देव सवितुर्दानि परासु एवं ॐ नमो शान्तिरन्तर्जुं शान्तिपृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। ॐ सर्वे काम्बाय गव्यदानगुं रसो यत्साम सर्वे कामे वैनन्मे तद्वेदानगुं रसेनाभिषिञ्चति। ॐ शान्तिः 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 सुशान्तिर्भवतु सर्वासु शान्तिर्भवतु सर्वदा सौमङ्गल्यमस्तु। ॐ हर हर महादेव नमः पार्वती पतये हर हर महादेव। बोल अम्बेश्वर महादेव की जय।